ॐ श्रीपरमात्मने नमः। यस्य स्मरणमात्रेण जन्म संसारे बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभुविष्णवे। नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभुविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्माणि शेषेण पावनानि चाशर्वशः युधिष्ठिरः शान्तनं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणम् इष्टवन्ताकं कमर्चन्तः प्राप्नुर्यो मानवाशुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारे बन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमम् अष्टमन्नां सहस्रेण पुरुषासत्तोत्थतः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन्निष्टवन्नाश्चञ्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षम् अष्टनित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः। यदि भक्त्या पुण्डरीकाक्षम् इष्टवैरक्षन्नरा सदा। परमं यो महत्तेजा परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानामप्ययोपितः। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णूनां सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभ्या परगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुरभट्कारो भूतिभव्यभवत्प्रभो। भूतिकृद्भूतिभृद्भावो भूतात्मा भूतिभावनः। भूतात्मा परमात्मा च मुक्तानां परमागतिः। अव्यया पुरुषः साक्षी क्षेत्रज्ञोऽक्षरेव च। योगो योगविदां नेता प्रधानपुरुषेश्वरः। नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः सर्वः शिवा स्थारुर्भूतादिनिरतिरव्यया। शम्भो भावनो भरितः प्रभवः प्रभुरीश्वरः। स्वयंभू शम्भुरादित्यः पुष्कराक्षो महाशनः। अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभुः। विश्वकर्मा मनुस्त्वष्टा अस्त्विष्ठायस्त्विरोधुरः। अग्राह्य शाश्वतः कृष्णो लोहिताक्षा प्रतर्दनः। प्रभूतिस्त्रिकुब्धां पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमा। अनुत्तमो दुराधर्षः कृतज्ञा कृतिरात्मवान्। सुरेशः शरणं शरणं विश्वरेतः प्रजाभवः। अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्ध्या सिद्ध्यः सर्वादिरच्युतः। वृषाकर्पिमयात्मा सर्वयोगविनिःसृतः। वसुरसुमनः सत्यः समात्मा संमितः शमा। अमोघः पुण्डरीकाक्षो वृषकर्मः वृषाकृतिः। रुद्रो बहुशिरा बभुर्विश्वयोनिः शुचिश्रवः। अमृतः शाश्वतः स्थाणुर्वरारोहो महातपः। सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः। वेदो वेदविद्यङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षासुराध्यक्षो धर्माध्यक्षा कृताकृतः। चतुरात्मा चतुर्व्यूहश्च चतुर्दृष्टिचतुर्भुजः। भ्राजिर्ष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः। अनघो विजयो जेता विश्वयोनिः पुनर्वसुः। उपेन्द्रो वामनः प्रांशुरमोघः शुचिरूर्जितः। अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः। वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो। शक्तिर्महादुतिः अनिर्देशो वपुः श्रीमान् मे आत्मा महार्दिदृक्। महेश्वासो महीभर्ता श्रीनिवासः शतं गतिः अनिरुद्धाशुरानन्दो गोविन्दो गोविन्दां पतिः। मरीचिर्दम्नो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभाश्रुतिपः पद्मनाभा प्रजापतिः। अमृतः शरदृक्सिंहः सन्धाता सन्निमानिस्थरः अजो दुर्मर्षणः शान्तः विश्वतात्मा सुरारिः। गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो वनिमिषः स्रग्वी वाचस्पतिरुदारधिः। अग्रणीर्ग्रामणिः श्रीमान् न्यायो नीता समीरणः सहस्रमूर्धा विश्वात्मः सहस्राक्षः सहस्रपात्। आवर्तनो निव्रातात्मा संव्रतः सम्प्रमर्दनः अहासंवर्सत्संवर्तको वह्निरनिलो धरणीधरः। सुप्रसादा प्रसन्नात्मा विशुद्धदृश्यभुग्विभु सत्कर्ता सत्कृतः साधुर्जन्मुर्नारायणो नरः। असङ्ख्येयो अप्रयात्मा विशिष्टाशिष्टकृच्छुचिः सिद्धार्थः सिद्धिसङ्कल्पः सिद्धिदा सिद्धिसाधनः। वृषाहि वृषभो विष्णुर्वृषपर्वा विशोदरः वर्धनो वर्धिमानश्च विविक्तः श्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः। ओजस्तेजो दुतिधरः प्रकाशात्मा प्रतापनः हृद्यः स्पष्टाक्षरो मन्त्रश्च चन्द्राशुभ्रास्करदुतिः। अमृतांशुद्भवो भानुः शशिबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः। भूतिभव्यभवन्नाथा पवनः पावनो नलः कामः कामकृतिकान्तः कामः कामप्रदा प्रभुः। युगादिकृतियुगावर्तो नैकमायो महाशनः अदृश्यो अव्यक्तरूपश्च सहस्रजित् दनन्तजित्। इष्टो विशिष्टाशिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधिकृत्कर्ता विश्वबाहुर्महीधरः। अच्युता प्रथिता प्राणः प्राणदो वाशवानुजः अपां निधिरधिष्ठानं प्रमत्तः प्रतिष्ठितः। स्कन्दाय स्कन्धरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुर् आदिदेवो पुरन्दरः। अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः। अनुकूलः शतावर्तः पदिनी पद्मनिभेक्षणः। पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत्। महार्दिरिशुद्धो वृद्धात्मः महाक्षो गरुडध्वजः। अतुलः शर्वो भीमः शमयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्डो लक्ष्मीमानिशमितिञ्जयः। विक्षरो रोहितो मार्गो हेतुर्दामोदरहशः। महीधरो महाभागो वेगवान् मिताशनः। उद्भवाक्षोभणो देवः श्रीगर्भः परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुहा। व्यवसायो व्यवस्थानः संस्थानायस्थान्दो ध्रुवः। परैः परमस्पष्टस्पष्टा पुष्टा शुभेक्षणः। रामो विरामो विरजो मार्गो नेयो नयो नयः। वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठा पुरुषः प्राणा प्राणदा प्रणवा पृथु। हिरण्यगर्भा शत्रुघ्नो व्याप्तो वायुरुदोक्षरः। ऋतः सुदर्शनः काला परमेष्ठी परिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारः स्थावरस्थाणु प्रमाणं बीजमव्ययम्। अनर्थो अर्थो महाकोशो महाभोगो महाधनः। अनिर्विण्याष्टविष्ठो अभूधर्मयूपो महामख। नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः शमीहना। यज्ञिच्छो महेजश्च कृतः शत्रं सतां गतिः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानिनोत्तमम्। सुव्रतः सुमुखा सूक्ष्मः सुभूषा सुहृदा सुहृत्। मनोहरो जित्क्रोधो विबाहुर्विदारणः। स्वापनाशो वशो व्यापी नैकात्मानैककर्मकृत्। वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः। धर्मगुप्धर्मकृद्धर्मी सदसदक्षरमक्षरम्। अविज्ञाता सहस्रांशुर्विधाता कृतिलक्षणः। गभस्तिनीमिः सत्त्वस्था सिंहो भूतिमहेश्वरः। आदिदेवो महादेवो देवेशो देवभृद्गुरुः। उत्तरो गोपतिर्गोप्तः ज्ञानगम्यपुरातनः। शरीरभूतिवृद्धोक्तः कपीन्द्रो भूरिदक्षिणः। सोमको अमृतपः सोमः। पुरुजिति पुरुषोत्तमः। विनयो जया शक्तिशन्भु दाशार्यः सात्वतां पतिः। जीवो विनयतः साक्षी मुकुन्दो अमिति विक्रमः। अम्भोनिधिरन्तात्मः महोदधिशयोऽन्तकः। अजो महार्यः स्वभाव्यो जितामित्रा प्रमोदनः। आनन्दो नन्दनो नन्दः सत्यहरिमातृविक्रमः। महर्षः कपिलः चार्या कृतज्ञो मेदनीपतिः। त्रिपद्यस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्त्रकृत्। महावराहो गोविन्दः सुषेणः कनकाङ्गदी। गुहो गभीरो गहनो गुप्तश्चक्रगदाधरः। वेद्या स्वाङ्गोजितः कृष्णो दृढा शङ्कर्षणोश्चतः। वरुणो वारुणो वृषः पुष्कराक्षो महामनः। भगवानिमबघानन्दी वनमाली हलायुधा। आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिशतमः। सुधन्वाखण्डपरिशुर्दा दारुणो द्रविणप्रदः। दिस्पृक्सर्वदृग्व्यासो वाचस्पतिर्यो निजः। त्रिसामः श्यामगाश्याम निर्वाणं भेषजं भिषक्। सन्न्यासिकृच्छमः शान्तो निष्ठः शान्तिः परायणम्। शुभाङ्गः शान्तिदासृष्टः कुमुदाकुलेशः। गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः। अनिर्वर्ती निवृत्तात्मा सञ्चेत्ता क्षेमकृच्छवः। श्रीवद्वक्षः श्रीवासः श्रीपतिः श्रीमताम्बरः। श्रीदः श्रीशः श्रीनिवासः श्रीनिधा श्रीविभावनः। श्रीधरः श्रीकरः श्रीशेयः श्रीमान् लोकत्रयाश्रयः। स्वच्छः शृङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः। विजितात्मा विधेयात्मः सत्कीर्तिरश्चिन्नसंशयः। उदीर्णः सर्वचक्षुषर्णीशः शाश्वतस्थिरः। भूषयो भूषणोतिर्विशोकः शोकनाशनः। अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः। अनिरुद्धो प्रतिरथा प्रद्युम्नो अमिति विक्रमः। कालिनेमिहावीर्यः शौर्यः शूरजनेश्वरः। त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः। कामदेवः कामपालः कामी कान्तः कृतागमः। अनिर्देशवपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः। ब्राह्मण्यो ब्रह्मकृति ब्रह्मा ब्रह्म ब्रह्म विवर्धनः। ब्रह्मविद् ब्राह्मणो ब्राह्मी। ब्रह्मज्ञो ब्राह्मणे प्रियः। महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वः महायज्ञो महाहविः। अष्टव्यः स्तोत्रियः स्तोत्रं स्तुता स्तोतारणप्रियः पूर्णः पूरितः पुण्यः पुण्यकीर्तिर्नामयः। मनोजवस्तीर्थिकरो वसु एतावशिप्रदः वशिप्रदो वासुदेवो वसुर्सुमनाहवि। सद्गतिः सत्कृतः सत्यः सद्भूतिसत्यपरायणः शूरसेनो यदुश्रेष्ठः सन्निवासासु यामुनः। भूतावासो वासुदेवः सर्वासु नीलनयो नलः दर्पः दर्पदो दर्प्तो दुर्धरो अथ पराजितः। विश्वमूर्तिर्महामूर्तिर्दीप्तिमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तः षट्मूर्तिर्शताननः। एको नैकः शवाकः किं यत् यत्पदनुत्तमम्। लोकबन्धुर्लोकनाथो माधवो भक्तिवत्सलः। सुवर्णवर्णो हेमाङ्गो वराङ्गश्च नन्दनाङ्गदी वीरः विस्मः शून्यो घृताशिरश्चलाश्चलः। अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः शक्तिमेधाधराधरः। तेजो वृषो द्युतिधरः सर्वशस्त्रभृतां वरः। प्रग्रहो निग्रहो व्यग्रहो नैकशृङ्गो गदाग्रजः। चतुर्मूर्तिश्चतुर्बाहुश्च चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्च चतुर्वेदिविदेकपात्। क्षमापरितो निवृत्तात्मा दुर्जेयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः। शुभाङ्गो लोकशारङ्गः सुतन्तुस्तन्तुवर्धनः। इन्द्रकर्मा महाकर्मा कृतिकर्मा कृतागमः। उद्भवः सुन्दरः सुन्दो रत्ननाभासुलोचनः। अर्कुवादिशनः शृङ्गी जयन्ता शर्वविजयी। सुवर्णाबिन्दुरुक्षोभ्या सर्ववागीश्वरेश्वरः। महाहृदो महाकर्तो महाभूतो महानिधिः। कुमुदः कुन्दरः कुन्दा पर्जन्या पावनो नीलः। अमृताशो अमृतः वपुः सर्वज्ञा सर्वतोमुखः। सुलभः सुव्रतः सिद्धा शत्रुजिच्छत्रुतापनः। न्यक्रोधो दुम्बरो वश्वत् अश्चारुरान्धनिषूदनः। सहस्रार्चिर्सप्तजिह्वा सप्तधा सप्तवाहना। अमृतु अमूर्तिरत्नोऽचिन्त्यो भयकृद्भयनाशनः। अरुणबृहत्कृशाय स्थूलो गुणभ्रन्निर्गुणो महान्। अधृता स्वादृतः स्वास्यः प्राग्वंशो वंशवर्धनः। भार्यव्रतकथितो योगी योगीशा सर्वकामदः। आश्रमः श्रमणाश्रामः सुपर्णो वायुवाहना। धनुर्धरो धनुर्वेदो धनुर्वेदो दण्डो दमयितादमः। अपराजिता सर्वशः नियन्ता नियमो यमः। सत्यवान् सात्विकः सत्या सत्यधर्मपरायणः। अभिप्राया प्रियार्होर्हे प्रियकृतिप्रीतिवर्धनः। विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग्विभो। रविर्विरोचनः सूर्यः सविता रविलोचनः। अनन्तो हुदिभुग्भोक्ता सुखदो नैकजोऽग्रजः। अनिर्विण्णः सदामर्षिः लोकाधिष्ठानमद्भुतः। सनात सनातनन्तमः कपिलः कपिलव्ययः। स्वस्तिदः स्वस्तिकृति स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः। अरुद्रः कुण्डली चक्री भृत्य विक्रमवर्जितशासनः। सप्तातिगा सन्दशः शिशिराः शैवरीकरः। अक्रूरः पेशलो दक्षो दक्षिणाक्षम्णाम्बरः। विद्वत्तमो वेतिभयः पुण्यश्रवणकीर्तनः। उत्तारुणो दुष्कृतिः पुण्यो दुःस्वप्नप्रश्नाशनः। वीरः रक्षणः शन्तो जीवनः पर्यवस्थितः। अनन्तरूपो अनन्त्री अर्जितमन्युर्भयापः। चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गा। जननो जन्मादिर्भीमः भीम पराक्रमः। आधारनिलयो धाता पुष्पहासा प्रजागरः। ऊर्ध्वगा शक्तिपथाचारः प्राणदा प्रणवापणः। प्राणं प्राणनिलयः प्राणभृत् प्राणजीवनः। तत्त्वं तत्त्वविदेकपात्मा जन्म मृत्युर्जरातिगः। भूर्भुवस्वः सस्तुरुस्तारः सविता प्रापितामहः। यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः। यज्ञव्रति यज्ञकृति यज्ञी यज्ञभुक् यज्ञसाधनः। यज्ञान्तिकृति यज्ञगुहिमन् मन्नादेव च। आत्मयोनि स्वयं जातो वैखानाशाङ्गायनः। देवकीनन्दनस्त्रष्टः क्षितीशः पापनाशनः। शङ्खवृन्नन्दकी चक्री शाङ्गन्धर्वगदाधरः। रथाङ्कपाणिरक्षोभ्या सर्वप्रहरणायुधः। सर्वप्रहरणायुधः। ॐ नमः इति। इतीदं कीर्तनीयस्य केशवस्य महामनः। नां शेषेण प्रकीर्तितं। या इदं शृणुया नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् शोमुत्रेः च मानवः। वेदान्तिको ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत्। वैश्यो धनसमृद्धः स्याच्छूद्रः सुखं वाप्नुयात्। धर्मार्थी प्राप्नुयात् धर्म अर्थार्थी चार्थमाप्नुयात्। कामान् वाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाम्। भक्तिमान् यः सदोत्थाय शुचिस्तगतमानसः सहस्रं वासुदेवस्य नाम्नामि तत्प्रकीर्तयेत्। यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च अचिरां श्रियं वाप्नोति श्रेयः प्राप्नोत्यनुत्तमम्। न भयं किञ्चिदाप्नोति वीर्यं तेजश्च विन्दतिः। भवति रोगो दुतिमान् बलिरूपगुणान्वितः। रोगार्तो मुच्यते रोगात् बद्धो मुच्येति बन्धनात्। भयान् मुच्येति भीतस्तु मुच्येतापन्नयापदः। दुर्गाण्डतितरत्याशु पुरुषः पुरुषोत्तमम् अष्टमन्नां सहस्रेण नित्यं भक्तिसमन्वितः। वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम्। न वासुदेव भक्तानां शुभं विद्यते क्वचित्। जन्म मृत्युजरा व्याधि भयं नैवोपजायते। इमं अस्तं धियानः श्रद्धा भक्तिसमन्वितः युज्येत आत्मसुखशान्तिः श्रीधृतस्मृतिर्कीर्तिभः। न क्रोधो न च मात्सर्ये न लोभो नाशुभामतिः। भवन्त्यः स्मृतिपुण्यानां भक्तानां पुरुषोत्तमः। दोषचन्द्रार्कनक्षत्रः खं दिशो भूर्मवोदधि। वासुदेवस्य वीरेण वेधित्राणि महात्मनः। शासुरासुरगन्धर्वं शैक्षोर्गराक्षसं जगति वशी वर्तितेदं कृष्णस्य साचराचरम्। इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतः। वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च। सर्वागमानामाचारः प्रथमं परिकल्पते। आचार्यप्रभवो धर्मः धर्मस्य प्रभुरच्युतः। ऋषयः पितरो देवा महाभूतानि धातवः। जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम्। योगो ज्ञानं तथा साख्यं विद्याः शिल्पादिकर्म च। वेदाः शास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात्। एको विष्णुर्महद्भूतं पृथग्भूतान्येकशः त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुग्व्ययः। इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेद्याइच्छेति पुरुषः श्रेयः प्राप्तुं सुखानि च। विश्वेश्वरमजं देवं जगता प्रभवाप्ययं भजन्ते ये पुष्कराक्षं न ते यान्ति पराभवम्। ॐ नमो इति। ॐ तत्सदिति श्रीमहाभारते शतसहस्रायां संहितायां वैयासिक्यमानुशासनिके पर्वणि भीमयुधिष्ठिरसंवादे श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रम्। ॐ नमो भगवते वासुदेवाय।